श्रीगणेशस्तवराजः। श्रीगणेशाय नमः। श्रीभगवानुवाच गणेशस्य स्तवं वक्ष्ये कलौ झटिति सिद्धिदं न न्यासो न च संस्कारो न होमो न च तर्पणं न मार्जनं च 50 सहस्रजपमात्रतः सिद्ध्यत्यर्चनतः 500 ब्राह्मणभोजनात्। ॐ अस्य श्रीगणेशस्तवराजमन्त्रस्य भगवान् सदाशिवऋषिः अनुष्टुप् छन्दः। श्रीमहागणपतिर्देवता। श्रीमहागणपतिप्रीत्यर्थे जपे विनियोगः। विनायकैकभावना समर्चना समर्पतिं प्रमोदकैः प्रमोदकैः प्रमोदमोदमोदकं यदर्पितं समर्पितं नवान्नधान्यनिर्मितं न खण्डितं न खण्डितं न खण्डमण्डनं कृतं सजातिकृत विजातिकृत स्वनिष्ठभेदवर्जितं निरञ्जनं च निर्गुणं निराकृतिं निष्क्रियं सदात्मकं चिदात्मकं सुखात्मकं परं पदं भजामि तं गजाननं स्वमाययात्तविग्रहं। गणाधिप त्वमष्टमूर्तिरीश सूनुरीश्वरस्त्वमम्बरं च शम्बरं धनञ्जयः प्रभञ्जन त्वमेव दीक्षितः क्षितिर्निशाकरः प्रभाकरश्चराचर प्रचार हेतुरन्तराय शान्तिकृत् अनेकदं तमालनीलमेकदन्तसुन्दरं गजाननं नमो गजाननामृताब्धिचन्दिरं समस्तवेदवादसत्कलाकलापमन्दिरं महान्तराय कृत् तमोर्कमाश्रितोन्दरुं परं सरत्नहेमघण्टिका निनादनोपुरस्वने मृदङ्गतालनादभेदसाधनानुरूपतः धिमिद्धिमित् तथोंग थोंग थेयि थेयि शब्दतो विनायकः शशाङ्खशेखरः प्रहृष्य नृत्यति सदा नमामि नायकैकनायकं विनायकं कलाकलापकल्पना निदानमादिरूपशं गणेश्वरं गुणेश्वरं महेश्वरात्मसंभवं स्वपादपद्मसेविनामपारवैभव प्रदं भजे प्रचण्डतुन्दिलं सदन्दशोकभूषणं सनन्दनादिवन्दितं समस्तसिद्धसेवितं सुरासुरौघयोः सदा जयप्रदं भयप्रदं समस्तविघ्नघातिनं स्वभक्तपक्षपातिनं कराम्बुजातकङ्कणः पदाब्जकिङ्किणो गणो गणेश्वरो गुणार्णवः फणीश्वराङ्गभूषण जगत्त्रयान्तराय शान्तिकारकोस्तुतारको भवार्णवस्थघोरदुर्गः चिदेकविग्रहः यो भक्तिप्रवणश्चराचर गुरोः स्तोत्रं गणेशाष्टकम् शुद्धः सञ्चयचेतसा यदि पठे नित्यं त्रिसन्ध्यं पुमान् तस्य श्रीरतुला स्वसिद्धिसहिता श्रीशारदा सर्वदा स्यातां तत्परिचारिके किल तदा का कामनानां कथाः। श्रीरुद्रयामलोक्ते गणेशस्तवराजः स्तोत्रं श्रीगणपत्यार्पणम् अस्तु। ॐ गं गणपतये नमः। श्रीगणेशाय नमः। श्रीभगवानुवाच गणेशस्य स्तवं वक्ष्ये कलौ झटिति सिद्धिदं न न्यासो न च संस्कारो न होमो न च तर्पणं न मार्जनं च 50 सहस्रजपमात्रतः सिद्ध्यत्यर्चनतः 500 ब्राह्मणभोजनात्। ॐ अस्य श्रीगणेशस्तवराजमन्त्रस्य
भगवान् सदाशिवऋषिः अनुष्टुप् छन्दः श्रीमहागणपतिर्देवता श्रीमहागणपतिप्रीत्यर्थे जपे विनियोगः। विनायकैकभावना समर्चना समर्पतिं प्रमोदकैः प्रमोदकैः प्रमोदमोदमोदकं यदर्पितं समर्पितं नवान्नधान्यनिर्मितं न खण्डितं न खण्डितं न खण्डमण्डनं कृतं सजातिकृद्विजातिकृत स्वनिष्ठभेदवर्जितं निरञ्जनं च निर्गुणं निराकृतिं हनिष्क्रियं सदात्मकं चिदात्मकं सुखात्मकं परं पदं भजामि तं गजाननं स्वमाययात्तविग्रहं। गणाधिप त्वमष्टमूर्तिरीश सूनुरीश्वरस्त्वमम्बरं च शम्बरं धनञ्जयः प्रभञ्जन त्वमेव दीक्षितः क्षितिर्निशाकरः प्रभाकरश्चराचर प्रचार हेतुरन्तराय शान्तिकृत् अनेकदन्तमाल नीलमेकदन्तसुन्दरं गजाननं नमो गजाननामृताब्धिचन्दिरं समस्तवेदवाद सत्कलाकलापमन्दिरं महान्तराय तमोर्कमाश्रितोन्दरुं परं सरत्नहेमघण्टिका निनादनोपुरस्वने मृदङ्गतालनादभेदसाधनानुरूपतः धिमिद्धिमित्तथोङ्ग थोङ्ग थेयि थेयि शब्दतो विनायकः शशाङ्खशेखरः प्रहृष्य नृत्यति सदा नमामि नायकैकनायकं विनायकं कलाकलापकल्पना निदानमादिरूपशं गणेश्वरं गुणेश्वरं महेश्वरात्मसम्भवं स्वपादपद्मसेविनामपार वैभवप्रदं भजे प्रचण्डतुन्दिलं सदन्दशोकभूषणं सनन्दनादिवन्दितं समस्तसिद्धसेवितं सुरासुरौघयोः सदा जयप्रदं भयप्रदं समस्तविघ्नघातिनं स्वभक्तपक्षपातिनं कराम्बुजातकङ्कणः पदाब्जकिङ्किणो गणो गणेश्वरो गुणार्णवः फणीश्वराङ्गभूषणः जगत्त्रयान्तराय शान्तिकारको स्तुतारको भवार्णवस्थघोरदुर्गः चिदेकविग्रहः यो भक्तिप्रवणश्चराचर गुरोः स्तोत्रं गणेशाष्टकम् शुद्धः सञ्चयचेतसा यदि पठे नित्यं त्रिसन्ध्यं पुमान् तस्य श्रीरतुला स्वसिद्धिसहिता श्रीशारदा सर्वदा स्यातां तत्परिचारिके किल तदा का कामनानां कथाः। श्रीरुद्रयामलोक्ते गणेशस्तवराजः स्तोत्रं श्रीगणपत्यार्पणम् अस्तु। ॐ गं गणपतये नमः। श्रीगणेशाय नमः। श्रीभगवानुवाच गणेशस्य स्तवं वक्ष्ये कलौ झटिति सिद्धिदं न न्यासो न च संस्कारो न होमो न च तर्पणं न मार्जनं च 50 सहस्र जपमात्रतः सिद्ध्यत्यर्चनतः 500 ब्राह्मणभोजनात्। ॐ अस्य श्रीगणेशस्तवराजमन्त्रस्य भगवान् सदाशिवऋषिः अनुष्टुप् छन्दः श्रीमहागणपतिर्देवता श्रीमहागणपतिप्रीत्यर्थे
जपे विनियोगः विनायकैकभावना समर्चना समर्पतिं प्रमोदकैः प्रमोदकैः प्रमोदमोदमोदकं यदर्पितं समर्पितं नवान्नधान्यनिर्मितं न खण्डितं न खण्डितं न खण्डमण्डनं कृतं सजातिकृत विजातिकृत स्वनिष्ठभेदवर्जितं निरञ्जनं च निर्गुणं निराकृतिं निष्क्रियं सदात्मकं चिदात्मकं सुखात्मकं परं पदं भजामि तं गजाननं स्वमाययात्तविग्रहं गणाधिप त्वमष्टमूर्तिरीश सूनुरीश्वरस्त्वमम्बरं च शम्बरं धनञ्जयः प्रभञ्जन त्वमेव दीक्षितः क्षितिर्निशाकरः प्रभाकरश्चराचर प्रचार हेतुरन्तराय शान्तिकृत अनेकदं तमालनीलमेकदन्तसुन्दरं गजाननं नमो गजाननामृताब्धिचन्दिरं समस्तवेदवादसत्कलाकलापमन्दिरं महान्तराय तमोर्कमाश्रितोन्दरुं परं सरत्नहेमघण्टिकानिनादनूपुरस्वने मृदङ्गतालनादभेदसाधनानुरूपतः धिमिद्धिमित् तथोंग थेयि थेयि शब्दतो विनायकः शशाङ्खशेखरः प्रहृष्य नृत्यति सदा नमामि नायकैकनायकं विनायकं कलाकलापकल्पना निदानमादिरूपशं गणेश्वरं गुणेश्वरं महेश्वरात्मसम्भवं स्वपादपद्मसेविनामपारवैभव भजे प्रचण्डतुन्दिलं सदन्दशोकभूषणं सनन्दनादिवन्दितं समस्तसिद्धसेवितं सुरासुरौघयोः सदा जयप्रदं भयप्रदं समस्तविघ्नघातिनं स्वभक्तपक्षपातिनं कराम्बुजातकङ्कणः पदाब्जकिङ्किणो गणो गणेश्वरो गुणार्णवः फणीश्वराङ्गभूषण जगत्त्रयान्तराय शान्तिकारको स्तुतारको भवार्णवस्थघोरदुर्गः चिदेकविग्रहः यो भक्तिप्रवणश्चराचर गुरोः स्तोत्रं गणेशाष्टकम् शुद्धः सञ्चयचेतसा यदि पठे नित्यं त्रिसन्ध्यं पुमान् तस्य श्रीरतुला स्वसिद्धिसहिता श्रीशारदा सर्वदा स्यातां तत्परिचारिके किल तदा का कामनानां कथाः श्रीरुद्रयामलोक्ते गणेशस्तवराजः स्तोत्रं श्रीगणपत्यार्पणम् अस्तु। ॐ गङ्गणपतये नमः। श्रीगणेशाय नमः। श्रीभगवानुवाच गणेशस्य स्तवं वक्ष्ये कलौ झटिति सिद्धिदं न न्यासो न च संस्कारो न होमो न च तर्पणं न मार्जनं च 50 सहस्रजपमात्रतः सिद्ध्यत्यर्चनतः 500 ब्राह्मणभोजनात्। ॐ अस्य श्रीगणेशस्तवराजमन्त्रस्य भगवान् सदाशिवऋषिः अनुष्टुप् श्रीमहागणपतिर्देवता श्रीमहागणपतिप्रीत्यर्थे जपे विनियोगः। विनायकैकभावना समर्चना समर्पतिं प्रमोदकैः प्रमोदकैः प्रमोदमोदमोदकं यदर्पितं समर्पितं नवान्नधान्यनिर्मितं न खण्डितं न खण्डितं न खण्डमण्डनं कृतं सजातिकृत विजातिकृत स्वनिष्ठभेदवर्जितं निरञ्जनं
निरञ्जनं च निर्गुणं निराकृतिं निष्क्रियं सदात्मकं चिदात्मकं सुखात्मकं परं पदं भजामि तं गजाननं स्वमाययात्तविग्रहं गणाधिप त्वमष्टमूर्तिरीश सूनुरीश्वरस्त्वमम्बरं च शम्बरं धनञ्जयः प्रभञ्जन त्वमेव दीक्षितः क्षितिर्निशाकरः प्रभाकरश्चराचर प्रचार हेतुरन्तराय शान्तिकृत् अनेकदं तमालनीलमेकदन्तसुन्दरं गजाननं नमो गजाननामृताब्धिचन्दिरं समस्तवेदवादसत्कलाकलापमन्दिरं महान्तराय तमोर्कमाश्रितोन्दरुं परं सरत्नहेमघण्टिकानिनादनोपुरस्वने मृदङ्गतालनादभेदसाधनानुरूपतः धिमिद्धिमित् तथोंग थोंग थेयि थेयि शब्दतो विनायकः शशाङ्खशेखरः प्रहृष्य नृत्यति सदा नमामि नायकैकनायकं विनायकं कलाकलापकल्पना निदानमादिरूपशं गणेश्वरं गुणेश्वरं महेश्वरात्मसम्भवं स्वपादपद्मसेविनामपारवैभव प्रदं भजे प्रचण्डतुन्दिलं सदन्दशोकभूषणं सनन्दनादिवन्दितं समस्तसिद्धसेवितं सुरासुरौघयोः सदा जयप्रदं भयप्रदं समस्तविघ्नघातिनं स्वभक्तपक्षपातिनं कराम्बुजातकङ्कणः पदाब्जकिङ्किणो गणो गणेश्वरो गुणार्णवः फणीश्वराङ्गभूषण जगत्त्रयान्तराय शान्तिकारकोस्तुतारको भवार्णवस्थघोरदुर्गः चिदेकविग्रहः यो भक्तिप्रवणश्चराचर गुरोः स्तोत्रं गणेशाष्टकम् शुद्धः संचय चेतसा यदि पठे नित्यं त्रिसन्ध्यं पुमान् तस्य श्रीरतुला स्वसिद्धिसहिता श्रीशारदा सर्वदा स्यातां तत्परिचारिके किल तदा का कामनानां कथाः श्रीरुद्रयामलोक्ते गणेशस्तवराजः स्तोत्रं श्रीगणपत्यार्पणम् अस्तु। ॐ गं गणपतये नमः। श्रीगणेशाय नमः। श्रीभगवानुवाच गणेशस्य स्तवं वक्ष्ये कलौ झटिति सिद्धिदं न न्यासो न च संस्कारो न होमो न च तर्पणं न मार्जनं च 50 सहस्रजपमात्रतः सिद्ध्यत्यर्चनतः 500 ब्राह्मणभोजनात्। ॐ अस्य श्रीगणेशस्तवराजमन्त्रस्य भगवान् सदाशिवऋषिः अनुष्टुप् छन्दः श्रीमहागणपतिर्देवता श्रीमहागणपतिप्रीत्यर्थे जपे विनियोगः। विनायकैकभावना समर्चना समर्पतिं प्रमोदकैः प्रमोदकैः प्रमोदमोदमोदकं यदर्पितं समर्पितं नवान्नधान्यनिर्मितं न खण्डितं न खण्डितं न खण्डमण्डनं कृतं सजातिकृद्विजातिकृत स्वनिष्ठभेदवर्जितं निरञ्जनं च निर्गुणं निराकृतिं निष्क्रियं सदात्मकं चिदात्मकं सुखात्मकं परं पदं भजामि तं गजाननं स्वमाययात्तविग्रहं गणाधिप त्वमष्टमूर्तिरीश सूनुरीश्वरस्त्वमम्बरं च शम्बरं धनञ्जयः प्रभञ्जन त्वमेव दीक्षितः क्षितिर्निशाकरः प्रभाकरश्चराचर
चराचर प्रचार हेतुरन्तराय शान्तिकृत अनेकदं तमाल नीलमेकदन्त सुन्दरं गजाननं नमो गजाननामृताब्धिचन्दिरं समस्तवेदवाद सत्कला कलापमन्दिरं महान्तराय कृत्तमोर्कमाश्रितोन्दरुं परं सरत्न हेम घण्टिका निनादनो पुरस्वने मृदङ्गतालनाद भेद साधनानुरूपतः धिमिद्धिमित् तथोंग थोंग थेयि थेयि शब्दतो विनायकः शशाङ्खशे खरः प्रहृष्य नृत्यति सदा नमामि नायकैकनायकं विनायकं कलाकलापकल्पना निदानमादिरूपशं गणेश्वरं गुणेश्वरं महेश्वरात्मसम्भवं स्वपादपद्मसेविनामपार वैभव भजे प्रचण्ड तुन्दिलं सदन्द शोकभूषणं सनन्दनादिवन्दितं समस्तसिद्धसेवितं सुरासुरौघयोः सदा जयप्रदं भयप्रदं समस्तविघ्नघातिनं स्वभक्तपक्षपातिनं कराम्बुजातकङ्कणः पदाब्जकिङ्किणो गणो गणेश्वरो गुणार्णवः फणीश्वराङ्गभूषणः जगत्त्रयान्तराय शान्तिकारको स्तुतारको भवार्णवस्थघोरदुर्गः चिदेकविग्रहः यो भक्तिप्रवणश्चराचर गुरोः स्तोत्रं गणेशाष्टकम् शुद्धः सञ्चय चेतसा यदि पठे नित्यं त्रिसन्ध्यं पुमान् तस्य श्रीरतुला स्वसिद्धिसहिता श्रीशारदा सर्वदा स्यातां तत्परिचारिके किल तदा का कामनानां कथाः श्रीरुद्रयामलोक्ते गणेशस्तवराजः स्तोत्रं श्रीगणपत्यार्पणम् अस्तु। ॐ गं गणपतये नमः। श्रीगणेशाय नमः। श्रीभगवानुवाच गणेशस्य स्तवं वक्ष्ये कलौ झटिति सिद्धिदं न न्यासो न च संस्कारो न होमो न च तर्पणं न मार्जनं च 50 सहस्रजपमात्रतः सिद्ध्यत्यर्चनतः 500 ब्राह्मणभोजनात्। ॐ अस्य श्रीगणेशस्तवराजमन्त्रस्य भगवान् सदाशिवऋषिः अनुष्टुप् छन्दः श्रीमहागणपतिर्देवता श्रीमहागणपतिप्रीत्यर्थे जपे विनियोगः। विनायकैकभावना समर्चना समर्पतिं प्रमोदकैः प्रमोदकैः प्रमोदमोदमोदकं यदर्पितं समर्पितं नवान्नधान्यनिर्मितं न खण्डितं न खण्डितं न खण्डमण्डनं कृतं सजातिकृत विजातिकृत स्वनिष्ठभेदवर्जितं निरञ्जनं च निर्गुणं निराकृतिं हनिष्क्रियं सदात्मकं चिदात्मकं सुखात्मकं परं पदं भजामि तं गजाननं स्वमाययात्तविग्रहं। गणाधिप त्वमष्टमूर्तिरीश सूनुरीश्वरस्त्वमम्बरं च शम्बरं धनञ्जयः प्रभञ्जन त्वमेव दीक्षितः क्षितिर्निशाकरः प्रभाकरश्चराचर प्रचार हेतुरन्तराय शान्तिकृत अनेकदं तमाल नीलमेकदन्त सुन्दरं गजाननं नमो गजाननामृताब्धिचन्दिरं समस्तवेदवाद सत्कला कलापमन्दिरं महान्तराय तमोर्कमाश्रितोन्दरुं परं सरत्न हेम घण्टिका निनादनो पुरस्वने मृदङ्गतालनाद भेद साधनानुरूपतः धिमिद्धिमित्
तथोंग थोंग थेयि थेयि शब्दतो विनायकः शशांक शेखरः प्रहृष्य नृत्यति। सदा नमामि नायकैकनायकं विनायकं कलाकलापकल्पना निदानमादिरूपशं गणेश्वरं गुणेश्वरं महेश्वरात्मसंभवं स्वपादपद्मसेविनामपार वैभवप्रदम् भजे प्रचण्डतुन्दिलं सदन्दशोकभूषणं सनन्दनादिवन्दितं समस्तसिद्धसेवितं सुरासुरौघयोः सदा जयप्रदं भयप्रदं समस्तविघ्नघातिनं स्वभक्तपक्षपातिनं कराम्बुजातकङ्कणः पदाब्जकिङ्किणो गणो गणेश्वरो गुणार्णवः फणीश्वराङ्गभूषणः जगत्त्रयान्तराय शान्तिकारकोऽस्तु तारको भवार्णवस्थघोरदुर्गः चिदेकविग्रहः यो भक्तिप्रवणश्चराचरगुरोः स्तोत्रं गणेशाष्टकम् शुद्धः सञ्चयचेतसा यदि पठे नित्यं त्रिसन्ध्यं पुमान् तस्य श्रीरतुला स्वसिद्धिसहिता श्रीशारदा सर्वदा स्यातां तत्परिचारिके किल तदा का कामनानां कथाः। श्रीरुद्रयामलोक्ते गणेशस्तवराजः स्तोत्रं श्रीगणपत्यार्पणम् अस्तु। ॐ गं गणपतये नमः। श्रीगणेशाय नमः। श्रीभगवानुवाच गणेशस्य स्तवं वक्ष्ये कलौ झटिति सिद्धिदं न न्यासो न च संस्कारो न होमो न च तर्पणं न मार्जनं च 50 सहस्रजपमात्रतः सिद्ध्यत्यर्चनतः 500 ब्राह्मणभोजनात्। ॐ अस्य श्रीगणेशस्तवराजमन्त्रस्य भगवान् सदाशिवऋषिः अनुष्टुप् छन्दः श्रीमहागणपतिर्देवता श्रीमहागणपतिप्रीत्यर्थे जपे विनियोगः। विनायकैकभावना समर्चना समर्पतिं प्रमोदकैः प्रमोदकैः प्रमोदमोदमोदकं यदर्पितं समर्पितं नवान्नधान्यनिर्मितं न खण्डितं न खण्डितं न खण्डमण्डनं कृतं सजातिकृत विजातिकृत स्वनिष्ठभेदवर्जितं निरञ्जनं च निर्गुणं निराकृतिं हनिष्क्रियं सदात्मकं चिदात्मकं सुखात्मकं परं पदं भजामि तं गजाननं स्वमाययात्तविग्रहं। गणाधिप त्वमष्टमूर्तिरीश सूनुरीश्वरस्त्वमम्बरं च शम्बरं धनञ्जयः प्रभञ्जन त्वमेव दीक्षितः क्षितिर्निशाकरः प्रभाकरश्चराचर प्रचार हेतुरन्तराय शान्तिकृत् अनेकदं तमालनीलमेकदन्तसुन्दरं गजाननं नमो गजाननामृताब्धिचन्दिरं समस्तवेदवादसत्कलाकलापमन्दिरं महान्तराय तमोर्कमाश्रितोन्दरुं परं सरत्नहेमघण्टिकानिनादनोपुरस्वने मृदङ्गतालनादभेदसाधनानुरूपतः धिमिद्धिमित् तथोंग थोंग थेयि थेयि शब्दतो विनायकः शशांक शेखरः प्रहृष्य नृत्यति। सदा नमामि नायकैकनायकं विनायकं कलाकलापकल्पना निदानमादिरूपशं गणेश्वरं गुणेश्वरं महेश्वरात्मसंभवं स्वपादपद्मसेविनामपार वैभवप्रदम्
भयप्रदम् भजे प्रचण्डतुन्दिलं सदन्दशोकभूषणं सनन्दनादिवन्दितं समस्तसिद्धसेवितं सुरासुरौघयोः सदा जयप्रदं भयप्रदं समस्तविघ्नघातिनं स्वभक्तपक्षपातिनं कराम्बुजातकङ्कणः पदाब्जकिङ्किणो गणो गणेश्वरो गुणार्णवः फणीश्वराङ्गभूषणः जगत्त्रयान्तराय शान्तिकारकोस्तुतारको भवार्णवस्थघोरदुर्गः चिदेकविग्रहः यो भक्तिप्रवणश्चराचरगुरोः स्तोत्रं गणेशाष्टकम् शुद्धः सञ्चयचेतसा यदि पठे नित्यं त्रिसन्ध्यं पुमान् तस्य श्रीरतुला स्वसिद्धिसहिता श्रीशारदा सर्वदा स्यातां तत्परिचारिके किल तदा का कामनानां कथाः श्रीरुद्रयामलोक्ते गणेशस्तवराजः स्तोत्रं श्रीगणपत्यार्पणम् अस्तु। ॐ गङ्गणपतये नमः। श्रीगणेशाय नमः। श्रीभगवानुवाच गणेशस्य स्तवं वक्ष्ये कलौ झटिति सिद्धिदं न न्यासो न च संस्कारो न होमो न च तर्पणं न मार्जनं च 50 सहस्रजपमात्रतः सिद्ध्यत्यर्चनतः 500 ब्राह्मणभोजनात्। ॐ अस्य श्रीगणेशस्तवराजमन्त्रस्य भगवान् सदाशिवऋषिः अनुष्टुप् छन्दः श्रीमहागणपतिर्देवता श्रीमहागणपतिप्रीत्यर्थे जपे विनियोगः। विनायकैकभावना समर्चना समर्पतिं प्रमोदकैः प्रमोदकैः प्रमोदमोदमोदकं यदर्पितं समर्पितं नवान्नधान्यनिर्मितं न खण्डितं न खण्डितं न खण्डमण्डनं कृतं सजातिकृद् विजातिकृत स्वनिष्ठभेदवर्जितं निरञ्जनं च निर्गुणं निराकृतिं निष्क्रियं सदात्मकं चिदात्मकं सुखात्मकं परं पदं भजामि तं गजाननं स्वमाययात्तविग्रहं। गणाधिप त्वमष्टमूर्तिरीश सूनुरीश्वरस्त्वमम्बरं च शम्बरं धनञ्जयः प्रभञ्जन त्वमेव दीक्षितः क्षितिर्निशाकरः प्रभाकरश्चराचर प्रचार हेतुरन्तराय शान्तिकृत् अनेकदं तमालनीलमेकदन्तसुन्दरं गजाननं नमो गजाननामृताब्धिचन्दिरं समस्तवेदवादसत्कलाकलापमन्दिरं महान्तराय कृत् तमोर्कमाश्रितोन्दरुं परं सरत्नहेमघण्टिका निनादनोपुरस्वने मृदङ्गतालनादभेदसाधनानुरूपतः धिमिद्धिमित् तथोंग थोंग थेयि थेयि शब्दतो विनायकः शशाङ्खशेखरः प्रहृष्य नृत्यति सदा नमामि नायकैकनायकं विनायकं कलाकलापकल्पना निदानमादिरूपशं गणेश्वरं गुणेश्वरं महेश्वरात्मसंभवं स्वपादपद्मसेविनामपारवैभव प्रदं भजे प्रचण्डतुन्दिलं सदन्दशोकभूषणं सनन्दनादिवन्दितं समस्तसिद्धसेवितं सुरासुरौघयोः सदा जयप्रदं भयप्रदं समस्तविघ्नघातिनं स्वभक्तपक्षपातिनं कराम्बुजातकङ्कणः पदाब्जकिङ्किणो गणो गणेश्वरो गुणार्णवः फणीश्वराङ्ग
भूषणः जगत्त्रयान्तराय शान्तिकारकोऽस्तु तारको भवार्णवस्थघोरदुर्गः चिदेकविग्रहः यो भक्तिप्रवणश्चराचरगुरोः स्तोत्रं गणेशाष्टकम् शुद्धः सञ्चयचेतसा यदि पठे नित्यं त्रिसन्ध्यं पुमान् तस्य श्रीरतुला स्वसिद्धिसहिता श्रीशारदा सर्वदा स्यातां तत्परिचारिके किल तदा का कामनानां कथाः। श्रीरुद्रयामलोक्ते गणेशस्तवराजः स्तोत्रं श्रीगणपत्यार्पणम् अस्तु। ॐ गं गणपतये नमः।